निवर्तिकालेन निरन्तरः शाश्वतः दिष्टि दुर्गा परमेश्वरी मनोग्रह मद मद पिशाच उच्छाडय उच्छाडय इग दिष्टि अगित दिष्टि पर दिष्टि विष दिष्टि विषम नाशय नाशय ॐ भट् स्वः स्वाहा अस्य महानक्षत्रे सिंहरासौ जातायाः गर्भयसोः शिरसोः नाभिः कपालोः मूल उष्णः शीतोषणः निवर्तिकालेन नागालम्ब देवतः परिपूर्ण कृपा कटाक्षेण फलः सिद्धिरस्तु ये भूतानि अगर्भदेभ्यः सर्वेषुतोः सर्वे तदा एदेततोः एततोः सोमः अरुततः सोमं देवतोभ्यः सोमनोः न क्रतोः न लोचल्यो न नलोः न चल्यो भवन्तकृताः पुण्यानः देवानः पदवी कवीनां ऋषेभ्यः